स्वस्ति श्रीगणनायकं गजमुखं मोरेश्वरं सिद्धिदम् बल्लाळो मुरडं विनायकहमं चिन्ता ले गिरिजात्मकं सुरवदम् विघ्नेश्वरं मोजरम् ग्रामे राञ्जन् स्वस्थितं गणपति कुर्यात् सदा मंगलं शुभमङ्गलसा वदान् गङ्गा सिन्धु सरस्वती च यमुना नर्मदा कावेरीशरयू महेन्द्रतनया शर्मन्वती वेदिका क्षिप्रावेत्रवती महासुरनदी ख्यात्या गया गण्डकी पूर्णा पूर्ण जलेः समुद्रसरिता कुर्यात् सदा मङ्गलं शुभमङ्गलसावधान् लक्ष्मी कौस्तुभ परिजातकः सूर्या चन्द्रमा गवाः कामदुदाः सुरेश्वरगजो रम्भादिदेवागना अश्वासप्तमुख विषमहरिदनु शङ्खोमृतं चाम्बुदे रत्नानिः चतुर्दशप्रतिदनं कुर्वन्ति वो मङ्गलं राजा भीमकरुक्मिनी सनयनी देखो निचिन्ता करी हि कन्या सगुणावरा नृपवरा कवनासिम्या देजे आताये कविचार कृष्णनवरा त्यासी समर्पुमने रुक्मिपुत्रवडि पुसने, कूर्या सदा मङ्गलं शुभमङ्गलसा वदान् लक्ष्मी कौस्तु बपाञ्चजनधनुः हरि रम्भाकुञ्जरपरिजातकसुधा देवेन्द्रहे आवरी दैत्या प्राप्तिसुराविदुविषहरा उच्चेश्रवा भास्करा धेनुवैद्यवधूवराशितवदा कुरिया सदा मंगल शुभ मंगल सवधान लाभ संतति संपदा बहुत लाभोतह सद्गुण साधोनी स्थिर कर्मयोग पुल्या वाबा न्धवाभूषणं सारे राष्ट्रधुरिण हेञ्चिकति कीर्तिकरा उज्ज्वलं गा तुमा वधूवरा देवो सदा मङ्गलं शुभमङ्गल सा विष्णुला कमलाशिमासि गिरिजा कृष्णा दशी रुक्मिणी सिन्दुला सरिता तरुषी लतिका चन्द्रा दशी रोहिणी रामासि जनकात्मजा प्रियशी सा वेत्री सत्यव्रतां तैषी हि वधुसाजिरिवरितसे हर्षे वरा स्यातां आली घडी समीप घे उनी या वा घरा गृहात्के पूजन करा अन्था पहाटे धरा दृष्टा दृष्टवधुवरा न करिता दोघे करावियुभि मा लक्ष्मी बहुगलबलानकरणे लक्ष्मीपते मङ्गलं सावधान।